नमस्ते श्रीकुलदेवे त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरे नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि। आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवे त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरे नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि। आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवे त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरे नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि। आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवे त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरे नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि। आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवी त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरी नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि। आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवी त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरी नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि। आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवी त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरी नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवी त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरी नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवी त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरी नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवी त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरी नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवी त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरी नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि। आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवी त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरी नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि। आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवी त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरी नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि। आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा। नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि। नमस्ते श्रीकुलदेवी त्वं भक्तानुग्रहकारिणि। धर्मरक्षाकरी नित्यं प्रसन्ना भव सर्वदा। त्वमेव जननी देवी त्वमेव परमागतिः। त्वमेव शरणं नित्यं त्वमेव परमं सुखं। करुणासागरी देवी दीनबन्धो दयामये। अनुकम्पां कुरु नित्यं कुलस्याभ्युदयं कुरु। सर्वमङ्गलमाङ्गल्ये सर्वाभीष्टप्रदायिनि। आयुरारोग्यसम्पत्तिं देहि मे कुलपूजिते। विद्यां बुद्धिं बलं धैर्यं यशः कीर्तिं च देहि मे। भक्तिं त्वयि दृढां देवी सर्वदा हृदि संस्थितां। दारिद्र्यं दुःखमज्ञानं रोगशोकभयं तथा नाशयासु महादेवी प्रसन्ना भव सर्वदा। सन्तति सौख्यमैश्वर्यं सौभाग्यं विजयं शुभं देहि मे कुलदेवी त्वं कृपया परमेश्वरे। शत्रून् संहार मे देवी विघ्नजालं विनाशय। सर्वकार्येषु सिद्धिं च भक्तानां प्रददासि। गृहे गृहे सदा लक्ष्मीः शान्तिर्भक्तिश्च वर्धताम्। त्वत्पादपद्मसंसक्तं मनो मे न विचाल्यताम्। यः पठेत् प्रातरुत्थाय श्रद्धया भक्तिसंयुतः तस्य सर्वाणि कार्याणि सिद्धिं यान्ति न संशय। कुलदेवी नमस्तुभ्यं नमस्ते भक्तवत्सले। रक्ष मां मम परिवारं सर्वदा शुभदायिनि।